श्रीदामोदराष्टकम्। श्रीगणेशाय नमः। सिन्धुदेशोद्भवो विप्रो नाम्ना सत्यव्रतः सुधीः विरक्त इन्द्रियार्थेभ्यस्त्यक्त्वा पुत्रगृहादिकम् वृन्दावने स्थितः कृष्णमारिराध दिवानिशम् निःस्वः सत्यव्रतो विप्रो निर्जने व्यग्रमानसः। कार्तिके पूजयामास प्रीत्या दामोदरं नृप तृतीयेऽहनि सकृद्भुङ्क्ते पत्रं मूलं फलं तथा पूजयित्वा हरिं स्तौति प्रीत्या दामोदराभिधम्। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियुलूखले धावमानं परामृष्टमत्यन्ततो दूतगोप्या रुदन्तं मुहुर्नेत्रयुग्मं मृजन्तं कराम्भुजयुग्मेन सातङ्कनेत्रं मुहुश्वासकं पत्रिरेखाङ्ककण्ठं स्थितं नौमि दामोदरं भक्तवन्द्यं वरं देवदेहीश मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपीह इदं ते वपुर्नाथ गोपालबालं सदा मे मनस्याभिरस्तां किमन्ये इदं ते मुखाम्भोजमत्यन्तनीलैर्वृतं कुन्तले स्निग्धवक्त्रस्य गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरं मे मनस्याभिरस्तामलं लक्षलाभै। नमो देव दामोदरानन्तविष्णो प्रसीद प्रभो दुःखजालाब्धिमग्रम् कृपादृष्टिवृष्ट्यातिदीनं च रक्ष गृहाणेश मामज्ञमेवाक्षिदृश्यम्। कुबेरात्मजौ वृक्षमूर्तिर्च यद्वत् त्वया मोचितो भक्तिभ्राजौ कृतौ च तथा प्रेम भक्तिं स्वकां मे प्रयच्छ न मोक्षोग्रहो मेऽस्ति दामोदरेह। नमस्ते सुधाम्ने स्फुरद्दीप्तधाम्ने तथोरथस्विश्वस्य धाम्ने नमस्ते। नमो राधिकायै त्वदीयप्रियायै नमोऽनन्तलीलाय देवाय तुभ्यम्। नारद उवाच। सत्यव्रतद्विजस्तोत्रं श्रुत्वा दामोदरो हरिः विद्युल्लीला चमत्कारो हृदये सैनिकैर्भूत्। सिन्धुदेशोद्भवो विप्रो नाम्ना सत्यव्रतः सुधीः विरक्त इन्द्रियार्थेभ्यस्त्यक्त्वा पुत्रगृहादिकम् वृन्दावने स्थितः कृष्णमारिराध दिवानिशम् निःस्वः सत्यव्रतो विप्रो निर्जने व्यग्रमानसः। कार्तिके पूजयामास प्रीत्या दामोदरं नृप तृतीयेऽहनि सकृद्भुङ्क्ते पत्रं मूलं फलं तथा पूजयित्वा हरिं स्तौति प्रीत्या दामोदराभिधम्। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियुलूखले धावमानं परामृष्टमत्यन्ततो दूतगोप्या रुदन्तं मुहुर्नेत्रयुग्मं मृजन्तं कराम्भुजयुग्मेन सातङ्कनेत्रं मुहुश्वासकं पत्रिरेखाङ्ककण्ठं स्थितं नौमि दामोदरं भक्तवन्द्यं। वरं देव देहीश मोक्षावधिं वा। न चान्यं वृणेऽहं वरेशादपीह इदं ते वपुर्नाथ गोपालबालं सदा मे मनस्याभिरस्तां किमन्ये। इदं ते मुखाम्भोजमत्यन्तनीलैर्वृतं कुन्तले स्निग्धवक्त्रस्य गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरं मे मनस्याभिरस्तामलं लक्षलाभै। नमो देव दामोदरानन्तविष्णो प्रसीद प्रभो दुःखजालाब्धिमग्रम् कृपादृष्टिवृष्ट्यातिदीनं च रक्ष ग्रहाणीश मामज्ञमेवाक्षिदृश्यम्। कुबेरात्मजौ वृक्षमूर्तिर्च यद्वत् त्वया मोचितो भक्तिभ्राजौ कृतौ च तथा प्रेम भक्तिं स्वकां मे प्रयच्छ। न मोक्षोग्रहो मेऽस्ति दामोदरेह। नमस्ते सुधाम्ने स्फुरद्दीप्तधाम्ने तथोरथस्विश्वस्य धाम्ने नमस्ते। नमो राधिकायै त्वदीयप्रियायै नमोऽनन्तलीलाय देवाय तुभ्यम्। नारद उवाच। सत्यव्रतद्विजस्तोत्रं श्रुत्वा दामोदरो हरिः विद्युल्लीला चमत्कारो हृदये सैनिकैर्भूत्। सिन्धुदेशोद्भवो विप्रो नाम्ना सत्यव्रतः सुधीः विरक्त इन्द्रियार्थेभ्यस्त्यक्ता पुत्रगृहादिकम्। वृन्दावने स्थितः कृष्णा मारिराध दिवानिशम्। निःस्वः सत्यव्रतो विप्रो निर्जने व्यग्रमानसः। कार्तिके पूजयामास प्रीत्या दामोदरं नृपा। तृतीये अहनि सकृद्भुङ्क्ते पत्रं मूलं फलं तथा पूजयित्वा हरिं स्तौति प्रीत्या दामोदराभिधाम्। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियुलूखले धावमानं परामृष्टमत्यन्ततो दूतगोप्या रुदन्तं मुहुर्नेत्रयुग्मं मृजन्तं कराम्भोजयुग्मेन सातङ्कनेत्रं मुहुश्वासकं पत्रिरेखाङ्ककण्ठं स्थितं नौमि दामोदरं भक्तवन्द्यं। वरं देव देहीश मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपीह इदं ते वपुर्नाथ गोपालबालं सदा मे मनस्याभिरस्तां किमन्ये। इदं ते मुखाम्भोजमत्यन्तनीलैर्वृतं कुन्तले स्निग्धवक्त्रस्य गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरं मे मनस्याभिरस्तामलं लक्षलाभै। नमो देव दामोदरानन्तविष्णो प्रसीद प्रभो दुःखजालाब्धिमग्रम् कृपादृष्टिवृष्ट्यातिदीनं च रक्ष ग्रहाणीश मामज्ञमेवाक्षिदृश्यम्। कुबेरात्मजौ वृक्षमूर्तिर्च यद्वत् त्वया मोचितो भक्तिभ्राजौ कृतौ च तथा प्रेम भक्तिं स्वकां मे प्रयच्छ। न मोक्षोग्रहो मेऽस्ति दामोदरेह। नमस्ते सुधाम्ने स्फुरद्दीप्तधाम्ने तथोरथस्विश्वस्य धाम्ने नमस्ते। नमो राधिकायै त्वदीयप्रियायै नमोऽनन्तलीलाय देवाय तुभ्यम्। नारद उवाच। सत्यव्रतद्विजस्तोत्रं श्रुत्वा दामोदरो हरिः विद्युल्लीला चमत्कारो हृदये सैनिकैर्भूत्। सिन्धुदेशोद्भवो विप्रो नाम्ना सत्यव्रतः सुधीः विरक्त इन्द्रियार्थेभ्यस्त्यक्त्वा पुत्रगृहादिकं वृन्दावने स्थितः कृष्णा मारिराध दिवानिशं निःस्वः सत्यव्रतो विप्रो निर्जने व्यग्रमानसः। कार्तिके पूजयामास प्रीत्या दामोदरं नृप तृतीये अहनि सकृद्भुङ्क्ते पत्रं मूलं फलं तथा पूजयित्वा हरिं स्तौति प्रीत्या दामोदराभिधाम्। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियुलूखले धावमानं परामृष्टमत्यन्ततो दूतगोप्या रुदन्तं मुहुर्नेत्रयुग्मं मृजन्तं कराम्भोजयुग्मेन सातङ्कनेत्रं मुहुश्वासकं पत्रिरेखाङ्ककण्ठं स्थितं नौमि दामोदरं भक्तवन्द्यं वरं देवदेहीश मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपीह इदं ते वपुर्नाथ गोपालबालं सदा मे मनस्याभिरस्तां किमन्यै इदं ते मुखाम्भोजमत्यन्तनीलैर्वृतं कुन्तले स्निग्धवक्त्रस्य गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरं मे मनस्याभिरस्तामलं लक्षलाभै। नमो देव दामोदरानन्तविष्णो प्रसीद प्रभो दुःखजालाब्धिमग्रम् कृपादृष्टिवृष्ट्यातिदीनं च रक्ष ग्रहाणेश मामज्ञमेवाक्षिदृश्यम्। कुबेरात्मजौ वृक्षमूर्तिर्च यद्वत् त्वया मोचितो भक्तिभ्राजौ कृतौ च तथा प्रेम भक्तिं स्वकां मे प्रयच्छ न मोक्षोग्रहो मेऽस्ति दामोदरेह। नमस्ते सुधाम्ने स्फुरद्दीप्तधाम्ने ततो रथस्विश्वस्य धाम्ने नमस्ते। नमो राधिकायै त्वदीयप्रियायै नमोऽनन्तलीलाय देवाय तुभ्यम्। नारद उवाच। सत्यव्रतद्विजस्तोत्रं श्रुत्वा दामोदरो हरिः विद्युल्लीला चमत्कारो हृदये सैनिकैर्भूत्। सिन्धुदेशोद्भवो विप्रो नाम्ना सत्यव्रतः सुधीः विरक्त इन्द्रियार्थेभ्यस्त्यक्त्वा पुत्रगृहादिकं वृन्दावने स्थितः कृष्णा मारिराध दिवानिशं निःस्वः सत्यव्रतो विप्रो निर्जने व्यग्रमानसः। कार्तिके पूजयामास प्रीत्या दामोदरं नृप तृतीये अहनि सकृद्भुङ्क्ते पत्रं मूलं फलं तथा पूजयित्वा हरिं स्तौति प्रीत्या दामोदराभिधाम्। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियुलूखले धावमानं परामृष्टमत्यन्ततो दूतगोप्या रुदन्तं मुहुर्नेत्रयुग्मं मृजन्तं कराम्भुजयुगमेन सातङ्कनेत्रं मुहुश्वासकं पत्रिरेखाङ्ककण्ठं स्थितं नौमि दामोदरं भक्तवन्द्यं वरं देवदेहीश मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपीह इदं ते वपुर्नाथ गोपालबालं सदा मे मनस्याभिरस्तां किमन्ये इदं ते मुखाम्भोजमत्यन्तनीलैर्वृतं कुन्तले स्निग्धवक्त्रस्य गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरं मे मनस्याभिरस्तामलं लक्षलाभै नमो देव दामोदरानन्त विष्णो प्रसीद प्रभो दुःखजालाब्धिमग्रम् कृपादृष्टिवृष्ट्यातिदीनं च रक्ष गृहाणेश मामज्ञमेवाक्षिदृश्यम् कुबेरात्मजौ वृक्षमूर्तिर्च यद्वत् त्वया मोचितो भक्तिभ्राजौ कृतौ च तथा प्रेम भक्तिं स्वकां मे प्रयच्छ न मोक्षोग्रहो मेऽस्ति दामोदरेह नमस्ते सुधाम्ने स्फुरद्दीप्तधाम्ने तथोरथस्विश्वस्य धाम्ने नमस्ते नमो राधिकायै त्वदीयप्रियायै नमोऽनन्तलीलाय देवाय तुभ्यम्। नारद उवाच सत्यव्रतद्विजस्तोत्रं श्रुत्वा दामोदरो हरिः विद्युल्लीला चमत्कारो हृदये सैनिकैर्भूत्। सिन्धुदेशोद्भवो विप्रो नाम्ना सत्यव्रतः सुधीः विरक्त इन्द्रियार्थेभ्यस्त्यक्ता पुत्रगृहादिकं वृन्दावने स्थितः कृष्णा मारिराध दिवानिशं निःस्वः सत्यव्रतो विप्रो निर्जने व्यग्रमानसः कार्तिके पूजयामास प्रीत्या दामोदरं नृप तृतीये सकृद्भुङ्क्ते पत्रं मूलं फलं तथा पूजयित्वा हरिं स्तौति प्रीत्या दामोदराभिधाम्। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियुलूखले धावमानं परामृष्टमत्यन्ततो दूतगोप्या रुदन्तं मुहुर्नेत्रयुग्मं मृजन्तं कराम्भुजयुग्मेन सातङ्कनेत्रं मुहुश्वासकं पत्रिरेखाङ्ककण्ठं स्थितं नौमि दामोदरं भक्तवन्द्यं वरं देवदेहीश मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपीह इदं ते वपुर्नाथ गोपालबालं सदा मे मनस्याभिरस्तां किमन्ये इदं ते मुखाम्भोजमत्यन्तनीलैर्वृतं कुन्तले स्निग्धवक्त्रस्य गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरं मे मनस्याभिरस्तामलं लक्षलाभै नमो देव दामोदरानन्त विष्णो प्रसीद प्रभो दुःखजालाब्धिमग्रम् कृपादृष्टिवृष्ट्यातिदीनं च रक्ष गृहाणेश मामज्ञमेवाक्षिदृश्यम् कुबेरात्मजौ वृक्षमूर्तिर्च यद्वत् त्वया मोचितो भक्तिभ्राजौ कृतौ च तथा प्रेम भक्तिं स्वकां मे प्रयच्छ। न मोक्षोग्रहो मेऽस्ति दामोदरेह। नमस्ते सुधाम्ने स्फुरद्दीप्तधाम्ने ततो रथस्विश्वस्य धाम्ने नमस्ते। नमो राधिकायै त्वदीयप्रियायै नमोऽनन्तलीलाय देवाय तुभ्यम्। नारद उवाच। सत्यव्रतद्विजस्तोत्रं श्रुत्वा दामोदरो हरिः विद्युल्लीला चमत्कारो हृदये सैनिकैर्भूत्। सिन्धुदेशोद्भवो विप्रो नाम्ना सत्यव्रतः सुधीः विरक्त इन्द्रियार्थेभ्यस्त्यक्त्वा पुत्रगृहादिकं वृन्दावने स्थितः कृष्णा मारिराध दिवानिशम्। निःस्वः सत्यव्रतो विप्रो निर्जने व्यग्रमानसः कार्तिके पूजयामास प्रीत्या दामोदरं नृप। तृतीये अहनि सकृद्भुङ्क्ते पत्रं मूलं फलं तथा पूजयित्वा हरिं स्तौति प्रीत्या दामोदराभिधम्। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियुलूखले धावमानं परामृष्टमत्यन्ततो दूतगोप्या रुदन्तं मुहुर्नेत्रयुग्मं मृजन्तं कराम्भोजयुग्मेन सातङ्कनेत्रं मुहुश्वासकं पत्रिरेखाङ्ककण्ठं स्थितं नौमि दामोदरं भक्तवन्द्यं वरं देवदेहीश मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपीह। इदं ते वपुर्नाथ गोपालबालं सदा मे मनस्याभिरस्तां किमन्यै। इदं ते मुखाम्भोजमत्यन्तनीलैर्वृतं कुन्तले स्निग्धवक्त्रस्य गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरं मे मनस्याभिरस्तामलं लक्षलाभै। नमो देव दामोदरानन्तविष्णो प्रसीद प्रभो दुःखजालाब्धिमग्रम्। कृपादृष्टिवृष्ट्यातिदीनं च रक्ष गृहाणेश मामज्ञमेवाक्षिदृश्यम्। कुबेरात्मजौ वृक्षमूर्तिर्च यद्वत् त्वया मोचितो भक्तिभ्राजौ कृतौ च तथा प्रेम भक्तिं स्वकां मे प्रयच्छ। न मोक्षोग्रहो मेऽस्ति दामोदरेह। नमस्ते सुधाम्ने स्फुरद्दीप्तधाम्ने ततो रथस्विश्वस्य धाम्ने नमस्ते। नमो राधिकायै त्वदीयप्रियायै नमोऽनन्तलीलाय देवाय तुभ्यम्। नारद उवाच। सत्यव्रतद्विजस्तोत्रं श्रुत्वा दामोदरो हरिः विद्युल्लीला चमत्कारो हृदये सैनिकैर्भूत्। सिन्धुदेशोद्भवो विप्रो नाम्ना सत्यव्रतः सुधीः विरक्त इन्द्रियार्थेभ्यस्त्यक्त्वा पुत्रगृहादिकं वृन्दावने स्थितः कृष्णा मारिराध दिवानिशम्। निःस्वः सत्यव्रतो विप्रो निर्जने व्यग्रमानसः कार्तिके पूजयामास प्रीत्या दामोदरं नृप। तृतीये अहनि सकृद्भुङ्क्ते पत्रं मूलं फलं तथा पूजयित्वा हरिं स्तौति प्रीत्या दामोदराभिधम्। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियुलूखले धावमानं परामृष्टमत्यन्ततो दूतगोप्या रुदन्तं मुहुर्नेत्रयुग्मं मृजन्तं कराम्भुजयुग्मेन सातङ्कनेत्रं मुहुश्वासकं पत्रिरेखाङ्ककण्ठं स्थितं नौमि दामोदरं भक्तवन्द्यं वरं देवदेहीश मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपीह इदं ते वपुर्नाथ गोपालबालं सदा मे मनस्याभिरस्तां किमन्ये इदं ते मुखाम्भोजमत्यन्तनीलैर्वृतं कुन्तले स्निग्धवक्त्रस्य गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरं मे मनस्याभिरस्तामलं लक्षलाभै नमो देव दामोदरानन्तविष्णो प्रसीद प्रभो दुःखजालाब्धिमग्रम् कृपादृष्टिवृष्ट्यातिदीनं च रक्ष गृहाणेश मामज्ञमेवाक्षिदृश्यम् कुबेरात्मजौ वृक्षमूर्तिर्च यद्वत् त्वया मोचितो भक्तिभ्राजौ कृतौ च तथा प्रेम भक्तिं स्वकां मे प्रयच्छ न मोक्षोग्रहो मेऽस्ति दामोदरेह नमस्ते सुधाम्ने स्फुरद्दीप्तधाम्ने तथोरथस्विश्वस्य धाम्ने नमस्ते नमो राधिकायै त्वदीयप्रियायै नमोऽनन्तलीलाय देवाय तुभ्यम्। नारद उवाच सत्यव्रतद्विजस्तोत्रं श्रुत्वा दामोदरो हरिः विद्युल्लीला चमत्कारो हृदये सैनिकैर्भूत्। सिन्धुदेशोद्भवो विप्रो नाम्ना सत्यव्रतः सुधीः विरक्त इन्द्रियार्थेभ्यस्त्यक्त्वा पुत्रगृहादिकं वृन्दावने स्थितः कृष्ण मारिराध दिवानिशं निःस्वः सत्यव्रतो विप्रो निर्जने व्यग्रमानसः कार्तिके पूजयामास प्रीत्या दामोदरं नृप तृतीये सकृद्भुङ्क्ते पत्रं मूलं फलं तथा पूजयित्वा हरिं स्तौति प्रीत्या दामोदराभिधाम्। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियुलूखले धावमानं परामृष्टमत्यन्ततो दूतगोप्या रुदन्तं मुहुर्नेत्रयुग्मं मृजन्तं कराम्भुजयुग्मेन सातङ्कनेत्रं मुहुश्वासकं पत्रिरेखाङ्ककण्ठं स्थितं नौमि दामोदरं भक्तवन्द्यं वरं देवदेहीश मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपीह इदं ते वपुर्नाथ गोपालबालं सदा मे मनस्याभिरस्तां किमन्ये इदं ते मुखाम्भोजमत्यन्तनीलैर्वृतं कुन्तले स्निग्धवक्त्रस्य गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरं मे मनस्याभिरस्तामलं लक्षलाभै नमो देव दामोदरानन्तविष्णो प्रसीद प्रभो दुःखजालाब्धिमग्रम् कृपादृष्टिवृष्ट्यातिदीनं च रक्ष। ग्रहाणीश मामज्ञमेवाक्षिदृश्यम् कुबेरात्मजौ वृक्षमूर्तिर्च यद्वत् त्वया मोचितो भक्तिभ्राजौ कृतौ च तथा प्रेम भक्तिं स्वकां मे प्रयच्छ न मोक्षोग्रहो मेऽस्ति दामोदरेह। नमस्ते सुधाम्ने स्फुरद्दीप्तधाम्ने तथोरथस्विश्वस्य धाम्ने नमस्ते। नमो राधिकायै त्वदीयप्रियायै नमोऽनन्तलीलाय देवाय तुभ्यम्। नारद उवाच। सत्यव्रतद्विजस्तोत्रं श्रुत्वा दामोदरो हरिः विद्युल्लीला चमत्कारो हृदये सैनिकैर्भूत्।